श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेनेऽस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। तद्विद्धि श्रीमद्गीताभाष्ये चतुर्थः अध्यायः, तत्र 34 श्लोकः। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः। कर्मयोगः स च बहुप्रकारः। कर्मयोगः अपि ज्ञानेन आवृतः चेत्, ज्ञानांशप्राधान्यं भजते चेत् मोक्षाय कल्पते। तत्रापि ज्ञानांशस्य परमं प्राधान्यञ्च उपपादितं। तादृशं ज्ञान संप्लावितं कर्म, ज्ञानेन परिपुष्टः कर्मयोगः क्रियमाणञ्च नित्यनैमित्तिकप्रायश्चित्तकाम्यादिरूपञ्च निखिलं दायित्वोचितं वर्णोचितं आश्रमोचितं च निखिलं कर्म फलाभिसन्धिरहितं कर्तृत्वानुसन्धान स्वकर्तृत्वानुसन्धानरहितं च यदा भवति तदानीं विनियोगपृथक्त्वन्यायेन मोक्षाय अपि भवति, भगवदवाप्तौ अपि साधनं भवति। अतः तत्र ज्ञानांशः प्रधानः। तज्ज्ञानांशस्य प्राधान्यं न हि सहसा अवगन्तुं शक्यते। तत्र उपदेशविशेषः अपेक्षितः। अनुभवविशेषविशिष्टानाम् उपदेशविशेषः अपेक्षितः। अनुभवपरिपूर्णाः ज्येष्ठाः यदा परमया कृपया एतन्मार्गदर्शनं कुर्वन्ति तदानीमेव एतदधिगम्य अवगत्य तत्र पूर्णरूपेण व्यापृतः सन् उद्दिष्टं फलम् अवाप्तुमर्हति। अतः तत्र उपदेशः, सत्सङ्गः, कथावार्तारूपेण विद्यमानः उपदेशपरम्पराविशेषः परमप्रधानः। उपदेशोऽपि तत्तादृशविषयकः न हि सहसा अवगन्तुं शक्यते, सहसा उपलब्धुं शक्यते। तदर्थं ज्येष्ठानाम् अनुभविनां श्रेष्ठानां च संग्रहः, उपसर्पणम् अपेक्षितम्। अतः हे अर्जुन तद्विद्धि एतादृशम् इदं रहस्यं त्वं परिप्रश्नेन सेवया प्रणिपातेन समर्पणेन
यावत्पर्यन्तं स्वस्य समर्पणं न भवति तावत्पर्यन्तं तत्तादृशः उपदेशः अपि समुपलब्धो न भवितुमर्हति। तदर्थं ज्येष्ठानाम् उपसर्पणं कृत्वा सेवया च तान् परिप्लाव्य तान् पुष्टान् कृत्वा प्रार्थनां करोति चेत् परिप्रश्नादिकं परितः प्रश्नः वारं वारं तद्विषयकं प्रश्नादिकं भवेत्, विभिन्नरीत्या भवेत्। साङ्गोपाङ्गप्रश्नादिकं कृत्वा अवगमनं भवेत्, तदानीमेव इदं शक्यम्। तदानीमेव ते ज्ञानिनः ज्ञानं ते उपदिश्यन्ति उपदेक्ष्यन्ति। तत्त्वदर्शिनः ते तत्त्वस्य साक्षात्कारकुशलाः ते त्वत्कृते उपदेक्ष्यन्ति। अर्जुनं निमित्तं कृत्वा भगवान् श्रीकृष्णः अस्मत्कृते उपदिशति यथा कथमपि ज्येष्ठानां गुरूणां सद्गुरूणाम् उत्तमानां च समाश्रयणं करोतु, तत्र वारं वारं परिप्रश्नादिकं करोतु, तेभ्यः उपदिष्टेन मार्गेण तत्त्वदर्शनं समवाप्नोतु इत्युपदिशति। यद्यपि अर्जुनस्य कृते एषः उपदेशः नापेक्षितः, सः परिप्रश्नं कुर्वन्नेव वर्तते, तदीयपरिप्रश्नस्य आधारेणैव सः श्रीकृष्णः सर्वज्येष्ठः जगतः एव सद्गुरुः आचार्यरूपेण विद्यमानः गीताचार्यः उपदेशमपि कुर्वन् वर्तते। तथापि एतादृशः उपदेशः सन्मार्गदर्शनादिकम् एवमेव अवाप्तव्यम्, तत्र एष एव मार्गः उत्तमः। स्वतन्त्ररूपेण किमपि इतस्ततः अवगत्य अध्ययनादिकं पठनादिकम् अवलोकनादिकं क्वा कृत्वा एवं रूपेण साक्षात्कारं प्राप्नोमि, तत्त्वदर्शनं प्राप्नोमि इति तु सार्वजनीनं न भवितुमर्हति। अतः तत्र सार्वजनीनः उत्तमः एकः मार्गः इति चेत् परिप्रश्नेन सेवया उपदेशप्राप्तिः, प्रणिपातेन उपदेशप्राप्तिः, उपदेशेनैव एतत् सन्मार्गादिकं शक्यम्। अतः ज्ञानं ज्ञानांशस्य प्राधान्यं तादृशज्ञानेन परिपुष्टकर्मविशेषे अस्माकं पूर्णरूपेण प्रवृत्तिः अपि तदानीमेव शक्या भवति। तदत्र भाष्यं तत् आत्मविषयं ज्ञानम्, आत्मविषयकं ज्ञानं किमिति अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति इति द्वितीयाध्याये भगवान् श्रीकृष्णः एव उपदेशमकरोत्। आत्मतत्त्वं तु तादृशम् अविनाशी। यदि इदं शरीरमेव आत्मतत्त्वं शरीरसम्बन्धिरूपेण विद्यमानमेव आत्मतत्त्वम् इत्येवं रूपेण चिन्तयति एतत् सर्वं तु विनाशि। इदं तु तत्त्वम् अविनाशी। इदम् अविनाशी इति कदा ज्ञातुं शक्नोति इति चेत् स्वतन्त्ररूपेण न, उपदेशपरम्परया एव, तन्मार्गेणैव। अतः स एव उत्तमः अपि मार्गः। तदर्थं वक्ति अत्र इति आरभ्य येषा ते भीता साङ्ख्ये इत्येतावत्पर्यन्तं योऽयम् उपदेशः कृतः सः सर्वोऽपि ज्ञानोपदेशः, नाम आत्मतत्त्वविषयकः उपदेशः। तदात्मतत्त्वविषयक उपदेशादिकं ज्ञानोपदेशादिकं
उपदेशमार्गेणैव स्वीकुरुष्व। मया उपदिष्टं मदुक्तकर्माणि वर्तमानः त्वं विपाकानुगुणं काले प्रणिपातपरिप्रश्नसेवाभिः विशदाकारं ज्ञानिभ्यो विद्धि। मया तु उपदेशः कृतः, तदुपदेशस्य रहस्यमपि स्पष्टप्रतिपत्त्यादिकमपि परिप्रश्नेन सेवया जानीहि। यद्यपि श्रीकृष्णः आत्मतत्त्वविषयकं उपदेशं साङ्ख्ययोगे अकरोदेव, अत एव सः साङ्ख्ययोगः अपि उक्तमेव खलु इति तूष्णीं न स्थिरो भव। मया अधीतम् इत्येवं रूपेण विभिन्नानां ग्रन्थानाम् अध्ययनमभवत् इत्येवं रूपेण तूष्णीं मा भव। यद्यपि अधीतविषये स्पष्टप्रतिपत्त्यादिकं वारं वारं परिप्रश्नादिना एव स्फुटं भवति, तत्परिप्रश्नादिकं कुत्र कार्यं? ज्येष्ठानां सविधे, अनुभविनां सविधे, ये परं तत्त्वदर्शिनः तेषां सन्निधौ एव। अतः तत्त्वदर्शिनां ज्ञानिनां सविधे प्रणिपातादिकं कृत्वा परिप्रश्नादिकं करोति चेत्, नाम मननादिकं कुर्वन् वारं वारं तद्विषयकं परिप्रश्नादिकं करोति चेत्, विभिन्नरीत्यापि परिप्रश्नादिकं करोति चेत् ते ज्ञानिनः त्वत्कृते उपदेक्ष्यन्ति, तदानीमेव स्फुटं भवति इत्यर्थः। मया उपदिष्टं त्वया श्रुतम् अनेन सर्वं स्पष्टम् इति तु न जानीहि इति तात्पर्यम्। अतः अधीतं सर्वमपि कालेनैव पक्वतां गच्छति। वारं वारं सब्रह्मचारिभिः तत्त्वविषयकविचिन्तनादिकरण अवसरे एव प्रश्नाः अपि समुद्भवन्ति। उत्पन्नस्य तस्य समाधानादिकम् आचार्यसम्मुखादेव अवगन्तुं प्राप्तुं शक्नोति। अतः यथा बालकस्य कृते शिक्षकः उपदिशति, तथा भगवान् श्रीकृष्णः वक्ति इदं तु उपदिष्टं, परन्तु तत् पक्वं तदानीमेव भवति यदा च तत्त्वदर्शिनां सान्निध्यात् एतद्विषयकं विमर्शादिकं समवाप्नोति। अतः तत् कुरुष्व इति च वक्ति। वेदवेदान्तादिशास्त्रेषु उपदिष्टं सर्वम् अधीतम् इत्यनेनैव पूर्णं न भवति। तस्य मननादिकं परिप्रश्नादिकं वारं वारं विभिन्नरीत्या विचिन्तनादिकं तत्त्वदर्शिनां सकाशात् उपदेशादिकं च भिन्नभिन्नप्रकारेण अवाप्तव्यम्। तदानीमेव अध्यात्मशास्त्रम् अधिगतं भवति। प्रथम अवसरे तु पूर्णरूपेण अध्ययने श्रवणे अपि इच्छा एव न भवति, प्रवृत्तिरेव नोदेति। एतदस्मत्कृते किमर्थम्? अस्मदपेक्षया तु एतत् सर्वथा सुदूरं विद्यमानम्। एवञ्च एतदस्मत्कृते एतस्मिन् वयसि नापेक्षितम् इत्येवं रूपेण अपि चिन्तयन्ति। अध्यात्मशास्त्रं तु वयसा सर्वथा वृद्धानां कृते एव, यूनां कृते न इति चिन्तयति। नवे वयसि यशान्तः सशान्त अभिधीयते। नवे वयसि एव उपशान्तिः भवेत्। पूर्णरूपेण आत्मतत्त्वविषयकजिज्ञासादिकं भवेत्। तदानीमेव सः शान्तिमृच्छति। पूर्णरूपेण धातवः परिपूर्णरूपेण क्षीणाः,
तदानीम् एतादृश अध्यात्मशास्त्रप्रवृत्त्यादिना स्पष्टप्रतिपत्त्यादिकं भवति इति तु वक्तुमेव न शक्यते। तदानीं तु आरम्भो भवति, वयः अधिगतो भवति, पूर्णो भवति, अध्ययनं स्पष्टं न भवत्येव, श्रुतमपि स्मृतमपि न भवितुमर्हति। अतः नवे वयसि यदा च प्रवृत्तिः श्रवणं मननादिकं परिप्रश्नादिकं भवति तदानीमेव ऊर्ध्वे वयसि तस्य स्पष्टप्रतिपत्त्यादिकं भवितुमर्हति, तदपि परिप्रश्नादिना अवाप्तुं शक्नोति इत्यर्थः। स्पष्टयन्ति। मया तु उपदिष्टं, मया तु कर्माणि अपि उपदिष्टानि, मदुक्तकर्माणि कर्मणि वर्तमानः त्वं, मया उक्तं यद्यत् कर्म अस्ति तत्सर्वमपि त्वया कर्तव्यं, नित्यनैमित्तिकप्रायश्चित्तादिकं दायित्वोचितं वर्णोचितम् आश्रमोचितं निखिलमपि तत्र विद्यमानः अपि यदा कर्म कुर्वन्नेव विपाकं प्राप्नोति तदाधारेण काले काले तत्तद्विषयकप्रकाशादिकं भवति, तदाधारेण वारं वारं जिज्ञासादिकम् उद्भवति, प्रश्नादिकं समुद्भवन्ति, तत्सर्वमपि समाहितं भवेत्, समाधानेन शान्तं भवेत्। तदर्थं तत्त्वदर्शिनाम् आश्रयं कुरुष्व, तेषां सेवां कुरुष्व, तेषां सन्निधौ प्रणिपातादिकं कुरुष्व। ते तव सेवया परिप्रश्नादिना प्रणिपातादिना प्रीताः सन्तः कुशलाः ते, अभिज्ञाः ते, तत्त्वदर्शिनः ते, तत्कृते ज्ञानम् उपदेक्ष्यन्ति। नाम उपदिष्टस्य तस्य समाधानादिकम्, उपदिष्टस्य तस्य उपदेश विषयक प्रश्नानां कृते समाधानादिकम्, अध्यात्मज्ञान विषयक स्पष्ट प्रतिपत्त्यादिकं कारयन्ति इत्यर्थः। अतः विशद आकारम् एतस्य कर्मयोगस्य ज्ञानयोगस्य सर्वस्यापि विशद आकारम् विस्तृतं प्रतिपत्त्यादिकम् अवाप्नोषि। अतः विशद आकारं ज्ञानिभ्यः विद्धि तद्विद्धि। ते ज्ञानिनः तत्त्वदर्शिनः खलु। तत्त्वदर्शिनः इति चेत् तत्त्वस्य साक्षात्कारकरणे कुशलाः। तत्त्वसाक्षात्कारः तेषां स्वरूपम्। बहूनां सविधे वयं कदाचित् प्रश्नादिकं कुर्मः, ते सहजसुलभे रूपेणैव तस्य प्रश्नस्य प्रत्युत्तरादिकं यच्छन्ति। एतत् कथमधिगतं येभिः, कदाधिगतं, तत्तु अस्माभिः चिन्तयितुमपि न शक्यते। यतोहि एतादृशमार्गेणैव ते तत्सर्वं विज्ञाय तत्त्वविषयादिकं तेषां स्वरूपमेव अभूत्। नाम एकरीत्या ते तादृशतत्त्वविषयक ज्ञानेन पूर्णाः सन्तः ज्ञानस्यैव एकः भौतिकः आकारः इव भान्ति। फिजिकल अपीयरेंस ऑफ नॉलेज, एक ज्ञान का एक घन स्वरूप एवं रूपेण भवति। सहज सुलभ रूपेण यस्य कस्यापि प्रश्नस्य या काचन जिज्ञासा भवतु तस्याः जिज्ञासायाः समाधानं स्पष्टरूपेण कुर्वन्ति। सर्वथा येभिः कदाचित् एतद्विषयकं चिन्तनमेव कृतं न स्यात्, यतोहि एते तु अध्यात्ममार्गिणः, अतः एतत् सर्वं तु एते न जानीयुः इत्येवं रूपेण विचिन्त्य अस्माभिः एषः प्रश्नः एतेषां सविधे कार्यः उत न कार्यः इति शङ्कया एव संशयेनैव प्रश्नोपस्थापनं कुर्मः, तथापि तस्य समाधानं सहज सुलभरूपेण कुर्वन्ति।
यतोहि ते साक्षात्कारकुशलाः तत्त्वान्। अतः साक्षात्कृत आत्मस्वरूप येषां कृते आत्मस्वरूपं स्पष्टं साक्षात्कृतम् अधिगतं प्रतिपत्त्या अवगतं तेषां कृते अन्यत् सर्वं सहजसुलभमेव। अतः ते साक्षात्कृत आत्मस्वरूपाः ज्ञानिनः तत्त्वदर्शिनः ज्ञानिनः। तेषां सविधे प्रणिपातादिभिः ज्ञानिनः प्रणिपातादिभिः सेविताः सन्तः तुष्टाः भवन्ति। तुष्टाः भूत्वा ज्ञानबुभुत्सया परितः पृच्छतः तव आशयम् आलक्ष्य ज्ञानमुपदेक्ष्यन्ति। कदाचित् तव प्रश्ने अपि स्पष्टता न स्यात्, तत् प्रश्नमपि स्पष्टं कृत्वा तस्य समाधानं यच्छन्ति। परन्तु प्रश्नः ज्ञानबुभुत्सया क्रियमाणः स्यात्, गुरोः आचार्यस्य ज्येष्ठस्य तस्य परीक्षणमुद्दिश्य क्रियमाणं प्रश्नविशेषादिकं न भवेत्। अतः ज्ञानबुभुत्सया परितः पृच्छतः, परितः वारं वारं विभिन्नरीत्या पृच्छतः तव प्रश्नस्य आशयमपि स्पष्टं विज्ञाय तद्विषयक जिज्ञासा परिहारादिकं ते कुर्वन्ति। उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। ततश्च 35 श्लोकः। आत्मयाथात्म्यविषयसाक्षात्काररूपस्य लक्षणमाह। तर्हि यत् आत्मसाक्षात्कारशीलाः गुरवः ज्येष्ठाः ते खलु तत्त्वदर्शिनः। एषः तत्त्वदर्शी इति कथम् अहं जानीयाम्? अतः तत्कृतेपि समाधानं यच्छन्ति। आत्मसाक्षात्कारस्य स्वरूपं किं भवेत् इति अवगच्छति चेत् तद् यत्र वर्तते तत्र शरणागतो भूत्वा परिप्रश्नादिकं कृत्वा सेवादिकं कृत्वा ततः समाधानादिकम् अवाप्तुं शक्नोति। अतः आत्मयाथात्म्य साक्षात्कारः इति चेत् कः, तस्य स्वरूपं किम्? तत् स्वरूपम् अवगतं भवति चेत् तादृशम् आत्मसाक्षात्कार स्वरूपं कुत्र विलसति इति किञ्चिदिव अन्वेषणं कर्तुं शक्नोति। अतः त्वत्कृते तादृश साक्षात्कारस्वरूपस्य लक्षणमपि उपपादयामि इति महत्या कृपया उपदिशति। यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि। आत्मसाक्षात्कारः इति चेत् एकस्य आत्मतत्त्वस्य तस्य ज्ञानं नाम स्पष्टप्रतिपत्तिः। सा प्रतिपत्तिः भवति चेत् अन्यत्र कुत्रापि मोहः न भवति। हे पाण्डव अर्जुन, यस्य आत्मतत्त्वस्य ज्ञानेन मोहः एव न जायते, अन्यत्र क्वापि तद्व्यतिरिक्ते कुत्रापि मोहः न भवति।
प्रपञ्चे शरीरादिषु शरीरसम्बन्ध्यादिषु शरीरसम्बन्धिसम्बन्ध्यादिषु कुत्रापि मोहः न भवति। न केवलं तावदेव परिपूर्णः प्रपञ्चः तस्मिन् आत्मतत्त्वे अवलोक्यमानः भवति। आत्मतत्त्वस्य साक्षात्कारो अभवत् चेत् आत्मतत्त्वात् व्यतिरिक्ते कुत्रापि मोहः न जायते। यत्र मोहः जायते इत्येवं रूपेण वर्तते एषः चिरचिदात्मकः प्रपञ्चः सः सर्वोऽपि एतस्मिन् आत्मतत्त्वे एव अवलोक्यमानः भवति, साक्षात्क्रियमाणः भवति। भूतजातमेव निखिलमपि एतस्मिन् तस्मिन् ज्ञानस्वरूपे आत्मनि मयि इति स्पष्टयति भगवान् श्रीकृष्णः। सर्वमपि यदि मयि पश्यति तदानीं तत्कृते आत्मसाक्षात्कारः अभवत् इत्यर्थः, नाम आत्मयाथात्म्यज्ञानम् अभूत् इत्यर्थः। एतदेव आत्मविषयकं यथार्थज्ञानम्। एतादृशम् आत्मविषयकं यथार्थज्ञानं केषां सविधे वर्तते इति अन्वेषणं कुरुष्व तेषाम् उपसर्पणं कृत्वा तत्र नतमस्तको भूत्वा तत्सेवादिना तादृशम् आत्मतत्त्वज्ञानं समवाप्नोतु परिप्रश्नादि मार्गेण इति तावत्पर्यन्तं तात्पर्यम्। तत्र भाष्यम् यज्ञानं ज्ञात्वा पुनः एवं देहाद्यात्माभिमानरूपं तत्कृतं ममताद्यास्पदं च मोहं च न यास्यसि येन देवमनुष्याद्याकारेण अननुसंहितानि सर्वाणि भूतानि स्वात्मनि एव द्रक्ष्यसि यतः तव अन्येषां च भूतानां प्रकृतिवियुक्तानां ज्ञानैकाकारतया साम्यं प्रकृतिसंसर्गदोषविनिर्मुक्तम् आत्मस्वरूपं सर्वं समम् इति च वक्ष्यते। निर्दोषं हि समं ब्रह्म। अथो मयि सर्वाणि भूतानि अशेषाणि द्रक्ष्यसि मत्स्वरूपसाम्याच्च परिशुद्धस्य सर्वस्य आत्मवस्तुनः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः इति हि वक्ष्यते। तथा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति इत्येवमादिषु नामरूपविनिर्मुक्तस्य आत्मवस्तुनः परं स्वरूपसाम्यम् अवगम्यते। अतः प्रकृतिविनिर्मुक्तं सर्वम् आत्मवस्तु परस्परं समं सर्वेश्वरेण च समम्। विस्तृतरूपेण अस्य व्याख्यानं भाष्यं कृत्वा स्पष्टयन्ति आचार्याः। यज्ञानं ज्ञात्वा पुनः मोहं न यास्यसि। यज्ञानं ज्ञात्वा इति चेत् समवाप्य मोहं न प्राप्नोति, तत् आत्मतत्त्वज्ञानं। कुत्र मोहं? प्रपञ्चे मोहं। प्रपञ्चे किमस्ति? देहादिकं। देहः, देहसम्बन्धिनः, देहसम्बन्धिसम्बन्धिनः, देहात्माभिमानरूपं तत्कृतं ममताद्यास्पदं च मोहं। देहे आत्माभिमानं, देहसम्बन्धिषु आत्माभिमानं, तदेव पुत्रात्मवादः इत्यादि रूपेण तत्र सर्वत्रापि ममता। तत् ममता आधारेणैव खलु मोहः भवति। यदि मम इति भवति तदानीं तस्मिन् मोहः, मम इति न भवति तर्हि मोह एव न भवति। परिपूर्णः प्रपञ्चः, तत्र एकं राष्ट्रं, तत्र एकं राज्यं, तत्र एकं मण्डलं, तत्र एकं नगरं,
नगरसमीपे च ग्रामः तस्य अन्यतमः ग्रामः तस्मिन् ग्रामे एकं गृहं गृहे ममता गृहसम्बन्धिषु ममता पत्नीपुत्रादिषु ममता गृहसम्बन्धि विद्यमानपदार्थादिषु वस्तुषु वस्त्रादिषु आभरणादिषु धनकनकादिविषयेषु ममता तदाधारेण तेषु वस्तुषु नगरे ग्रामविषये सर्वत्रापि मोहः यः एतादृशं मोहं न यास्यति यदि मोहं न यास्यसि येन मोहं न यास्यसि येन च देवमनुष्याद्याकाराणि अननुसंहितानि सर्वाणि भूतानि स्वात्मनि एव द्रक्ष्यसि यस्य ज्ञानेन नाम आत्मतत्त्वविषयकज्ञानं भवति चेत् तद्विहाय एतत् सर्वमपि सर्वथा अनपेक्षितमेव एतत् सर्वमपि एतदधीनमेव एतस्मिन्नेव पश्यति द्रक्ष्यसि सर्वं तस्यैव विभिन्नस्वरूपेण विद्यमानं स्वरूपादिकं देवमनुष्यतिर्यक्स्थावरादिरूपेण स एव परमात्मा तस्यैव अयं विस्तारः तदीयमेव इदं सर्वं न मदीयम् तदीयः एव अयं देहः न मदीयः तदीयः एव अहमपि जीवः न अहं स्वतन्त्रः इति देव सर्वमपि अननुसंहितं सर्वाणि भूतानि स्वात्मनि यदि पश्यति स्वस्य आत्मरूपेण विद्यमाने परमात्मनि यदि पश्यसि द्रक्ष्यसि किमर्थम् एवं तदानीमेव समता दृष्टिः भवति निर्दोषं हि समं ब्रह्म सर्वं ज्ञानैकाकारतया समानं तव अन्येषाञ्च भूतानां प्रकृतिवियुक्तानां ज्ञानैकाकारतया एतत् सर्वमपि आत्मतत्त्वम् इत्येवं रूपेण विद्यमानं निखिलमपि केवलं ज्ञानस्वरूपं स च आत्मतत्त्वरूपेण विद्यमानः एषः परमात्मापि ज्ञानस्वरूपः तत्र दोषसंस्पर्शः नास्ति तत्तु समं सर्वत्रापि समानरूपेणैव ज्ञानाकारेणैव सर्वत्र व्याप्तः कुत्रापि उच्चावचभावः अपि नास्ति उच्चावचभावो अस्ति चेत् तद् निर्दुष्टं न भवति अतः निर्दोषं हि समं ब्रह्म इत्येवं रूपेण यत् अग्रे वक्ष्यते तदाधारेण एतादृश समता बुद्धिः सर्वं परमपुरुषे एव विद्यमानं परमात्मनः एव सर्वत्रापि व्याप्य ज्ञानाकारेण समानरूपेण विद्यमानस्वरूपं च यदि अवगच्छति इत्यर्थः आत्मस्वरूपं सर्वं समम् इति च वक्ष्यमाणप्रकारेण यदि जानासि इत्यर्थः अथ मयि सर्वाणि भूतानि सर्वत्रापि स एव ज्ञानस्वरूपेण समानरूपेण व्याप्य वर्तते एवञ्च सर्वमपि चिरचिदात्मकं जगत् पूर्णरूपेण मयि वर्तते अशेषाणि निखिलान्यपि आत्मनि मयि येन द्रक्ष्यसि नाम येन ज्ञानेन येन तत्त्वज्ञानेन द्रक्ष्यसि यावत्पर्यन्तम् आत्मतत्त्वविषयकं ज्ञानं स्पष्टप्रतिपत्तिरूपं न भवति तावत्पर्यन्तम् इदं सर्वं भगवदधीनं तदधीनम् इत्येवं रूपेण परिज्ञानमपि न भवितुमर्हति अतः अशेषेण सर्वाण्यपि
तृणकाष्ठादिकं निखिलमपि अणुरेणु तृणकाष्ठादिकं सर्वमपि यदि द्रक्ष्यसि मत्स्वरूपसाम्यं साम्याच्च परिशुद्धस्य सर्वस्य आत्मवस्तुनः सर्वत्रापि समानरूपेण अहमेव अस्मि तत्सर्वमेवपि अहं यो अस्मि तदधीनमेव अतः परिशुद्धस्य सर्वस्य आत्मवस्तुनः इदं ज्ञानम् उपाश्रित्य मम साधर्म्यमागताः एतादृशं समस्वरूपत्वं ब्रह्मतत्त्वस्य अवगत्य मम साधर्म्यं मत्समानमागताः यथा अहं सर्वत्रापि समानरूपेण पश्यामि तथा एतेपि समानरूपेण सर्वं द्रष्टुम् अर्हाः भवन्ति इति यद् वक्ष्यते तदाधारेण विद्यमानाः विद्वांसः इत्यर्थः तथा विद्वान् पुण्यपापे विधूय यदा च मम साधर्म्यमागताः इत्येवं रूपेण भवति नाम सर्वत्र समं पश्यति इति चेत् मत्समानः अभवत् इत्यर्थः तदानीं यथा अहं निर्दुष्टः तथा सोऽपि निर्दुष्टः भवति नाम पुण्यपापादिरूप अनादिकालप्रवृत्तपापादिकं निखिलमपि अपगतं भवति अतः विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति इत्याद्युक्तरीत्या समताम् आप्नोति इत्यर्थः साधर्म्यमागतः भवति इत्येवमादिषु नामरूपविनिर्मुक्तस्य आत्मवस्तुनः परं स्वरूपसाम्यम् अवगम्यते आत्मतत्त्वस्य परमं श्रेष्ठं स्वरूपसाम्यम् अतः प्रकृतिविनिर्मुक्तं सर्वम् आत्मवस्तु परस्परं समं सर्वेश्वरेण च समं प्रकृतियुक्तं यत् आत्मस्वरूपं वर्तते आत्मतत्त्वं तत् सर्वं ज्ञानाकारेण समं वर्तते समानमेव अहमपि आत्मा त्वमपि आत्मा सोऽपि आत्मा तत्र कुत्रापि भेदो नास्ति केवलम् एतादृश मांसशोणितादि विशिष्ट शरीराद्यवाप्त्या एव विषमता दृश्यते सः प्रकृतिसम्बन्धेन समवाप्तः अतः एतादृश समता बुद्धिः यदा भवति प्रकृतिविनिर्मुक्तं च सर्वम् आत्मवस्तु परस्परं समम् इति आलोकयति नाम आत्मानः सर्वेपि चेतनाः समानाः इत्येवं रूपेण पश्यति एवञ्च एतत् निखिलमपि आत्मतत्त्वं परमेश्वरेण तेन परमपुरुषेण सह अपि समं तदपि ज्ञानाकारम् इदमपि ज्ञानाकारम् तेन तद् परमं साम्यमुपैति इत्युक्तं खलु मम साधर्म्यमागताः इति तादृशसमानताञ्च यदा पश्यति तदानीम् एव एतत् आत्मतत्त्वं तत्त्वदर्शनम् अभवत् इत्यर्थः आत्मतत्त्वविषयकं तत्त्वदर्शनम् अभवत् इत्यर्थः तदेव तत्त्वदर्शनम् एतादृशदर्शनं येषां वर्तते ते तत्त्वदर्शिनः अतः एतादृशदर्शनं यत्र क्वापि अस्ति वा इति विमृश्य अवलोक्य तेषां सन्निधिं गत्वा तत्सन्निधिं गत्वा प्रणिपातादिना सेवादिना च परिप्रश्नादिकं कृत्वा स्पष्टप्रतिपत्त्यादिकम् अवाप्तव्यम् अतः एतत् एवं क्रमेणैव त्वं विद्धि जानीहि इत्येवं रूपेण उपपादयति एतदवगन्तव्यम् एतादृशं ज्ञानम् एतेषां सविधे वर्तते एतस्य ज्ञानस्य स्वरूपम् एतादृशम् इति स्पष्टरूपेण उपदेशं करोति भगवान् श्रीकृष्णः अर्जुनं निमित्तं कृत्वा यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि ॐ अस्तु अग्रे श्वः आलोकयामः।